अमृतांशुद्भवो भानुः शशिबिन्दुः सुरेश्वरः। अमृतांशूद्भवो भानुः शशिबिन्दुः सुरेश्वरः। औषधं जगतः सेतुः सत्यधर्मपराक्रमः। औषधं जगतः सेतुः सत्यधर्मपराक्रमः। भूतभव्यभवन्नाथः पवनः पावनो नलः। भूतभव्यभवन्नाथः पवनः पावनो नलः। कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः। कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः। युगादिकृद्युगावर्तो नैकमायो महाशनः। युगादिकृद्युगावर्तो नैकमायो महाशनः। अदृश्यो व्यक्तरूपश्च सहस्रजिदन्तजित्। अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित्। इष्टो विशिष्टशिष्टेष्टा शिखण्डी नहुषो वृषः। इष्टो विशिष्टशिष्टेष्टः शिखण्डी नहृषो हृषः। क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः। क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः। अच्युतः प्रदितः प्राणः प्राणदो वासवानुजः। अच्युतः प्रदितः प्राणः प्राणदो वासवानुजः। अपां निधिरधिष्ठानमप्रमत्तः प्रतिष्ठितः। अपां निधिरधिष्ठानामप्रमत्तः प्रतिष्ठितः। स्कन्दस्कन्दधरो धुर्यो वरदो वायुवाहनः। स्कन्दस्कन्दधरो धुर्यो वरदो वायुवाहनः। वासुदेवो बृहद्भानुः आदिदेवः पुरन्दरः। वासुदेवो बृहद्भानुः आदिदेवः पुरन्दरः। अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः। अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः। अनुकूलशतावर्तः पद्मी पद्मनिभेक्षणः। अनुकूलशतावर्तः पद्मी पद्मनिभेक्षणः। पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत्। पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत्। महर्तिरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः। महर्तिवृद्धो वृद्धात्मा महाक्षो गरुडध्वजः। अतुलः शरभो भीमः समयज्ञो हविर्हरिः। अतुलः शरभो भीमः समयज्ञो हविर्हरिः। सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः। सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः। विक्षरो रोहितो मार्गो हेतुर्दामोदरः सः। विक्षरो रोहितो मार्गो हेतुर्दामोदरः सः। महीधरो महाभागो वेगवानमिताशनः। महीधरो महाभागो वेगवानमिताशनः।